अन्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठाचर्मणां ब्रह्मणस्पदः आनशृण्वन्नोतिभिश्चेदसादरं महागणाधिपतये नमः प्रणो देवी सरस्वती वाजभिर्वाजिनीवलीधीनामो महासरस्वती नमः गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः श्रीगुरुभ्यो नमः हरिः ओम् पुरुषोत्तमाय महादोक्षजाय महानारसिंहाय महाच्युताय महाजनार्दनाय महाउपेन्द्राय महारये महाजीकृष्णाय महाजीकृष्णपरब्रह्मणे नमः तिष्ठन्तो भूतपिशाचाः ये तेषामविरोधिना ब्रह्मकर्मसमारभे भूद्भुवश्चुवरो मम जयमानसुवाता समस्तक्षद्वारा श्री परमेश्वर दिशा परमेश्वर प्रियचर्तम शुभाभ्यां शुभेशवरे मुहूर्ते महाश्वरकया प्रतमानस्य अद्य ब्रह्मणः द्वितीयपरार्धेश्वरः विभय वैवश्वतमनुद्रेकलिगर्भवादे जम्बूद्वीपे प्रथमवर्षे प्रदगण्डे मेरोदक्षिणदिग्भागे श्रीशैलस्याग्नेय प्रदेशे दक्षिणागामिजर्मध्यप्रदेशे शिवालये शिवसन्निधौ स्मृतमानानां व्यावहारिकछात्रमाणानां सुश्री प्लवनां संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे तृतीयायां वासरः वासरस्तु भानुवासरयुक्तायां शुभवासरे शुभनक्षत्र शुभयोग शुभकर्णे एवं विषयविशिष्टायां शुभदधौ श्री परमेश्वर दिशा परमेश्वर प्रीत्यर्थौ तस्यां देवदेवोत्तमस्या देवता सार्वभौमस्या श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्या आदिमध्यान्तरहितस्या चतुर्दशभुवनाधीश्वरस्य श्री गंगा पार्वती समेत रामलिंगेश्वर स्वामी देवता उद्देश्य गंगा पार्वती समेत रामलिंगेश्वर स्वामी देवता प्रीत्यर्थम कार्तिक मास पर्वदिनाक्षे कर्मणि परमेश्वर प्रीत्यर्थो महन्यासपूर्वकृतवाराभिषेकाक्षमदि कर्मकर्ष्यस्यां श्रीमान शिवदः गोत्रः भारद्वाज गोत्रः मधुर श्रीनिवास नामधेयस्य ध्रुवज्ञः नागज्योत्सरा नामध्यः भरद्वाज नामधेयस्य सह कुटुम्बस्य भारद्वाज गोत्रोद्भवस्य मधुर रविचंद्र कुमार नामधेयस्य सीता महालक्ष्मी नामध्यः सुभाष चंद्रमन्वित नामधेयस्य रूपेश चंद्र भरद्वाज नामधेयस्य सह कुटुम्बस्य भारद्वाज गोत्रोद्भवस्य मधुर लक्ष्मी नरसिंहराव नामधेयस्य सरोजा नामध्यः ऋषिक नामधेयस्य यजमानस्य जननीं सरस्वती नामध्यः सह कुटुम्बस्य भारद्वाज गोत्रोद्भवस्य मधुर पाण्डुरंगे नामधेयस्य श्रीनिवास नामधेयस्य कुमारस्य यजमानस्य रामकृष्ण नामधेयस्य सौदामिनी नामध्यः सह कुटुम्बस्य भारद्वाज गोत्रोद्भवस्य मारेल वेंकट लक्ष्मी प्रसादराव नामधेयस्य इंदिरा कुमारी नामध्यः अभिषेक नामधेयस्य अनुक्त्या नामध्यः यजमानस्य जननीं सावित्रम्मा नामध्यः सह कुटुम्बस्य श्रीवत्स गोत्रोद्भवस्य कुमारभट्टराघव नामध्यः कुमार्याः स्तुति नामध्यः सह कुटुम्बस्य चंद्रकुल गोत्रोद्भवस्य जोगिपति मल्लिकार्जुनराव नामधेयस्य नागलक्ष्मी नामध्यः नारायण स्वामी नामधेयस्य अंजना मानसा नामवत्यः सह कुटुम्बस्य पैरिमल गोत्रोद्भवस्य वेंकटेश नामधेयस्य सुब्बम्मा नामध्यः अशोक रेड्डी नामधेयस्य सह कुटुम्बस्य सानग ब्रह्मर्षि गोत्रोद्भवस्य सानाल नारायणाचार्य नामधेयस्य सरस्वती नामवत्यः वेंकट नारायणाचार्य नामधेयस्य लक्ष्मी दुर्गा नामवत्यः तेजा नामवत्यः हेमंताचार्य नामधेयस्य वेंकट मन्विताचार्य नामधेयस्य सह कुटुम्बस्य इन्नोल गोत्रोद्भवस्य मल्लंग लक्ष्मी रेड्डी नामधेयस्य वेंकटतम्मा नामवत्यः बालगाज रेड्डी नामधेयस्य चिन्नबालगाज रेड्डी नामधेयस्य सह कुटुम्बस्य काशी गोत्रोद्भवस्य चिदल गंगराज नामधेयस्य श्रीदेवी नामवत्यः श्री अविनाश कुमार नामधेयस्य तनुश्री नामवत्यः जोगेन्द्र नामधेयस्य आदिमा नामवत्यः सह कुटुम्बस्य शिवन कायजमानस्य काशी गोत्रोद्भवस्य चिदल वेंकटेश्वर नामधेयस्य मालकोटम्मा नामवत्यः मानसा नामवत्यः ज्ञानेश नामधेयस्य सह कुटुम्बस्य पेरुमल गोत्रोद्भवस्य पेरुमाल गोत्रोद्भवस्य देवरेड्डी विजयभास्कर नामधेयस्य कोटेश्वर नामवत्यः स्नेहिता नामधेयस्य पद्मप्रिया नामवत्यः पूजा नामधेयस्य सह कुटुम्बस्य निर्मल गोत्रोद्भवस्य कुलवा रामांजनेय नामधेयस्य लक्ष्मी पावनी नामवत्यः ऋषिकेश रेड्डी नामधेयस्य मन्वित रेड्डी नामधेयस्य सह कुटुम्बस्य कुलवायजमानस्य मेरुगोल गोत्रोद्भवस्य कुलवा बालुराज नामधेयस्य लक्ष्मी देवी नामवत्यः वेंकट आनंद रेड्डी नामधेयस्य सुनील नामधेयस्य सह कुटुम्बस्य बुधनाळ गोत्रोद्भवस्य गुम्मा पिच्चम्मा नामवत्यः राजेंद्र प्रसाद नामधेयस्य सह कुटुम्बस्य चित्रपेल गोत्रोद्भवस्य चिन्न वेंकट रेड्डी नामधेयस्य वेंकटराम रेड्डी नामधेयस्य विजय निर्मला नामवत्यः जयलक्ष्मी नामवत्यः निवास रेड्डी नामधेयस्य श्रेया नामवत्यः सह कुटुम्बस्य पराशर गोत्रोद्भवस्य लक्ष्मी कुमार नामधेयस्य जय श्री नामवत्यः वेंकटराज श्रीनिवास नामधेयस्य पावनी नामवत्यः सह कुटुम्बस्य मुदनोळ गोत्रोद्भवस्य बैरेड्डी श्रीनिवास रेड्डी नामधेयस्य रमण नामवत्यः वेंकट सांबशिवा रेड्डी नामधेयस्य वेंकट शिवपार्वती नामवत्यः सह कुटुम्बस्य वशिष्ठ गोत्रोद्भवस्य योगशेष साईबाबा नामधेयस्य नागश्वेता नामवत्यः रामयोग प्रसादराव नामधेयस्य शारदम्मा नामवत्यः पवन वेदव्यास नामधेयस्य सह कुटुम्बस्य मुदनोळ गोत्रोद्भवस्य चलमा रेड्डी नामधेयस्य मल्लेश्वरी नामवत्यः रामांजनेय नामधेयस्य सत्यानंद नामधेयस्य यजमानस्य जननी पिच्चम्मा नामवत्यः सह कुटुम्बस्य काश्यप गोत्रोद्भवस्य दगुबाडि भास्करराव नामधेयस्य वरजा कुमारी नामवत्यः सिंधुरा नामवत्यः प्रद्युम्ना नामवत्यः सह कुटुम्बस्य काश्यप गोत्रोद्भवस्य दगुबाडि सत्यनारायण नामधेयस्य गिरिजा कुमारी नामवत्यः कृष्ण नामधेयस्य मधुरिमा नामवत्यः पस्नीट गोत्रोद्भवस्य यदवशेट्टी राजेंद्र नामधेयस्य रमादेवी नामवत्यः देशकांत नामधेयस्य ज्योत्सना नामवत्यः सह कुटुम्बस्य इन्नोल गोत्रोद्भवस्य आर्गट्ल वेंकटेश रेड्डी नामधेयस्य सरस्वती नामवत्यः शेखर रेड्डी नामधेयस्य सुभाष नामवत्यः निशांत रेड्डी नामधेयस्य भव्यश्री नामवत्यः सह कुटुम्बस्य इन्नोल गोत्रोद्भवस्य आर्गट्ल श्रीनिवास रेड्डी नामधेयस्य शिरीषा नामवत्यः जसुदा नामवत्यः कुंदन श्री नामवत्यः
सह कुटुंबस्य कौशिकस्कोत्रोद्भवस्य वज्रबलि गौरीबलि शासनामधेयस्य कोटेश्वरनामधेयस्य पद्मजानामधेयस्य आदित्य शिवनारायणामधेयस्य सह कुटुंबस्य कौंडिन्यस्कोत्रोद्भवस्य विश्वराज प्रभाकररावनामधेयस्य दुर्गम्मनामधेयस्य स्वरूपनामधेयस्य सह कुटुंबस्य हरितस्कोत्रोद्भवस्य देवरकोण्ड श्रीनिवासनामधेयस्य सत्यश्रीनामत्यः श्रीकरनामधेयस्य सह कुटुंबस्य आत्रेयस्कोत्रोद्भवस्य नारपराजु आनंदगोपीकृष्णनामधेयस्य अनघानामत्यः अनसूयानामत्यः सह कुटुंबस्य कौण्डिन्यस्कोत्रोद्भवस्य वेलमूरि विजयनरसिंह शर्मनामधेयस्य लक्ष्मी सुरेखानामत्यः श्रीकरनामधेयस्य सह कुटुंबस्य कौशिकस्कोत्रोद्भवस्य लक्ष्मी नरसिंहजन्मनामधेयस्य राज्यलक्ष्मीनामत्यः शेषसायिनामधेयस्य यजमानस्य धर्मवत्याः अर्चनानामत्यः सह कुटुंबस्य सानगरसुगोत्रोद्भवस्य दार्ल सुनीलकुमारनामधेयस्य चन्द्रनामत्यः हरिचन्द्रनामत्यः श्रीधन्यनामत्यः सह कुटुंबस्य सवनीलगोत्रोद्भवस्य इदरवेङ्कटेश्वरनामधेयस्य रमादेवीनामत्यः पूजा वैष्णवीनामत्यः अक्षरानामत्यः धनुंजयनामधेयस्य सह कुटुंबस्य पीलिगोत्रोद्भवस्य पीक्लेपोलयनामधेयस्य बालकम्मनामत्यः वेङ्कटसूर्यबाबुनामधेयस्य लक्ष्मी भवानीनामत्यः कौण्डिन्यस्कोत्रोद्भवस्य चिल्लर श्रीनिवासनामधेयस्य राज्यलक्ष्मीनामत्यः श्रीकरनामधेयस्य वेङ्कटेश्वरनामधेयस्य सह कुटुंबस्य पटलगोत्रोद्भवस्य शिवरामकृष्णनामधेयस्य हरिप्रियानामत्यः पन्निकानामत्यः श्रीहर्षनामत्यः सह कुटुंबस्य मुद्रोद्भवस्य कुंद्र श्रीकांत रेड्नामधेयस्य गृहलक्ष्मीनामत्यः मोक्षदानामत्यः सह कुटुंबस्य मुद्रोद्भवस्य यर्रगोल गोपीनामत्यः आदिलक्ष्मीनामत्यः बालरङ्गनामधेयस्य भावनानामत्यः श्रीकान्तनामधेयस्य सह कुटुंबस्य बालवेलगोत्रोद्भवस्य पाशं पद्मानामत्यः सह कुटुंबस्य तगनोलगोत्रोद्भवस्य कोलगट्ल रामरेड्नामधेयस्य वेङ्कटनारायणनामत्यः वेङ्कटशायी तेजस्वरेड्नामधेयस्य जसवन्तरेड्नामधेयस्य सह कुटुंबस्य येरुवाकुलगोत्रोद्भवस्य सिंगारेड्डी वेङ्कटरेड्डिनामधेयस्य श्रावणीनामत्यः गौतमरेड्डिनामधेयस्य भावग्रहनामत्यः सह कुटुंबस्य पसुनीलगोत्रोद्भवस्य यादव शेट्टी राजेन्द्रनामधेयस्य रमादेवीनामत्यः देशकान्तनामधेयस्य ज्योत्स्नानामत्यः आर्यपटेलनामधेयस्य भारद्वाजगोत्रोद्भवस्य भरतभूषणनामधेयस्य श्रीवाणीनामत्यः श्रीकृतिनामत्यः सह कुटुंबस्य सभान्धवस्य आयुष्याभिवृद्ध्यर्थं श्रीमान्सुधागोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य तिरुपतम्मानामत्यः वेङ्कटसुब्बनामधेयस्य वेङ्कटसुमाञ्जलिनामत्यः वेङ्कटचरणनामधेयस्य वेङ्कटमनोजकुमारनामधेयस्य सह कुटुंबस्य कुलनीलगोत्रोद्भवस्य वेङ्कटचन्द्रसुब्बनामधेयस्य वसुन्धरानामत्यः वेङ्कटहरिहरनामधेयस्य वेङ्कटहरिषितानामत्यः सह कुटुंबस्य काश्यपसगोत्रोद्भवस्य कोणबुले श्यामला दुर्गा प्रसाद शर्मानामधेयस्य अंजलि सुधानामत्यः सह कुटुंबस्य श्रीवत्सगोत्रोद्भवस्य वरुण शिवकुमारनामधेयस्य सत्यलक्ष्मीनामत्यः वेङ्कटशाय लक्ष्मीशायिसुनन्दनामत्यः हरिचन्द्रनामधेयस्य चिदम्बर अनिरुद्ध शर्मनामधेयस्य सह कुटुंबस्य कौणिसगोत्रोद्भवस्य देवलपल्लि भानुकुमारनामधेयस्य रम्यानामत्यः सह कुटुंबस्य मुनिलगोत्रोद्भवस्य काडेबल्लि राजेनामधेयस्य तिरुपतम्मानामत्यः राजशेखरनामधेयस्य सह कुटुंबस्य पसुनीलगोत्रोद्भवस्य बालूर तिरुपतिनामधेयस्य लीलावतीनामत्यः लक्ष्मी प्रणतिनामत्यः जितेश्वरनामधेयस्य सह कुटुंबस्य चंदुरट्लगोत्रोद्भवस्य वरिचल वेङ्कटसुब्बारेड्डिनामधेयस्य चिन्नम्मानामत्यः माधवरेड्डिनामधेयस्य पार्वतीनामत्यः मोक्षज्ञानामत्यः वेङ्कटसहस्रानामत्यः सह कुटुंबस्य शिवनारायणरेड्डिनामधेयस्य पावनीनामत्यः वेङ्कटनारायणरेड्डिनामधेयस्य वेङ्कटप्रतापरेड्डिनामधेयस्य सह कुटुंबस्य रेचलगोत्रोद्भवस्य उत्साहचन्द्रकेश्वरनामधेयस्य कोटेश्वरीनामत्यः लक्ष्मीचैतन्यनामत्यः चरणतेजनामधेयस्य चन्द्रलिखितानामत्यः सह कुटुंबस्य विरजालगोत्रोद्भवस्य चन्दनप्रतपोलयनामधेयस्य रङ्गलक्ष्मणामत्यः कोण्डयनामधेयस्य नागलक्ष्मीनामत्यः रघुरामनामधेयस्य हरिनाथनामधेयस्य विरुण्डयनामधेयस्य सुभरत्तालनामत्यः अभिरामनामधेयस्य कृष्णनामधेयस्य लीला गैयानामत्यः कार्तिकेयनामधेयस्य सह कुटुंबस्य देशलगोत्रोद्भवस्य पत्तुलपीठनामधेयस्य आदिलक्ष्मणामत्यः मालकोण्डरायनामधेयस्य बालनागम्मनामत्यः मधुप्रियानामत्यः माधुरीनामत्यः सह कुटुंबस्य शिवलीलगोत्रोद्भवस्य आञ्जनेयनामधेयस्य आदिलक्ष्मीनामत्यः अरुणेश्वरीनामधेयस्य अनन्तरीयनामधेयस्य विष्णुनामधेयस्य सह कुटुंबस्य पशुपिल्लगोत्रोद्भवस्य जम्मल तिरुपतिनामधेयस्य रावलनामत्यः विजयभरतनामधेयस्य लक्ष्मीप्रसूनानामत्यः जयश्रीनामत्यः जयकृष्णनामधेयस्य श्रीनिवासनामधेयस्य प्रसादनामधेयस्य सह कुटुंबस्य पौगुलगोत्रोद्भवस्य काडेबल्लि आवलीनामधेयस्य कोडम्मनामत्यः हरिकुमारनामधेयस्य भाग्यलक्ष्मीनामत्यः हिंदू श्रीनामत्यः अशोकनामधेयस्य पद्मानामत्यः कौशिकनामधेयस्य वैष्णवीनामधेयस्य सह कुटुंबस्य मैलबालगोत्रोद्भवस्य शेखरनामधेयस्य वेङ्कटगुरम्मनामत्यः महीनामत्यः पुष्पमाधवीनामत्यः सह कुटुंबस्य विल्लगोत्रोद्भवस्य मुकु वेङ्कटरामरेड्डिनामधेयस्य नारायणमनामत्यः श्रीनिवासरेड्डिनामधेयस्य श्रीलक्ष्मीपावलीनामत्यः चैतन्यरेड्डी नामधेयस्य विल्लगोत्रोद्भवस्य वोहश्रीनामत्यः सह कुटुंबस्य तगनोलगोत्रोद्भवस्य अन्नमरेड्डी वेङ्कटरेड्डिनामधेयस्य सुब्बम्मनामत्यः कोण्डारेड्डिनामधेयस्य ज्योतिर्मयनामत्यः उज्ज्वलरेड्डिनामधेयस्य चन्द्ररेड्डिनामधेयस्य सह कुटुंबस्य वेन्नेलगोत्रोद्भवस्य सिंगालरेड्डी माधवरेड्डिनामधेयस्य अनुषानामत्यः सहस्रनामत्यः मणिकन्ठरेड्डिनामधेयस्य सह कुटुंबस्य विल्लगोत्रोद्भवस्य चितं श्रीनिवासनामधेयस्य मौनिकानामत्यः तुलसीनामत्यः शायीकृष्णनामधेयस्य नित्यश्रीनामत्यः सह कुटुंबस्य काशीगणगोत्रोद्भवस्य दोसपाडि बालनरसिंहनामधेयस्य तुलसी पार्वतीनामत्यः श्रीकान्तनामधेयस्य चिन्नवेङ्कटेश्वरनामधेयस्य वेङ्कटमहेश्वरनामधेयस्य सह कुटुंबस्य पैडिबालगोत्रोद्भवस्य मल्लिकार्जुननामधेयस्य तिरुपतम्मानामत्यः रामोनामधेयस्य नवीननामधेयस्य सह कुटुंबस्य काशीगमलगोत्रोद्भवस्य केशवनामत्यः वेङ्कटनरेन्द्रनामधेयस्य सह कुटुंबस्य
जलनीलगोत्रोद्भवस्य नीलवादिलक्ष्मणामोच्यः वेङ्कटब्रह्मणामधेयस्य यमुनानामोच्यः नानी वेङ्कटप्रणवरोषन् विराट्नामधेयस्य साहित्यनाग सञ्जनानामोच्यः साकुटुम्बस्य भगीरबालगोत्रोद्भवस्य मोरा कृष्णारेड्नामधेयस्य सावित्रनामोच्यः कल्याणनामोच्यः वेङ्कटरूपानामोच्यः वेङ्कटविनोदरेड्नामधेयस्य वेङ्कटेनामधेयस्य सह कुटुम्बस्य सनवीयगोत्रोद्भवस्य कुत्याल वेङ्कटेश्वरनामधेयस्य रमणं मानामवत्यः रमणं मानामोच्यः सह कुटुम्बस्य कञ्चलगोत्रोद्भवस्य कूडूरु तिरुपतिनामधेयस्य रमणं मानामोच्यः गुरुवैनामधेयस्य सुजातानामधेयस्य भरद्वाजनामधेयस्य मनोजनामधेयस्य सह कुटुम्बस्य रेवालगोत्रोद्भवस्य मुवा वेङ्कटनामधेयस्य श्रीलक्ष्मीनामोच्यः ब्रह्माण्डनामधेयस्य लक्ष्मीनामोच्यः वेङ्कटेश्वरनामधेयस्य सह कुटुम्बस्य रेवालगोत्रोद्भवस्य मुवा आञ्जनेयनामधेयस्य मंगम्मानामोच्यः रामलिंगारेड्नामधेयस्य सुरेशरेड्नामधेयस्य सह कुटुम्बस्य विरजालगोत्रोद्भवस्य चित्तवेङ्कटेश्वरनामधेयस्य गङ्गम्मानामोच्यः श्रीनिवासनामधेयस्य वीरनारायणनामधेयस्य सह कुटुम्बस्य देवशट्टगोत्रोद्भवस्य देववती किरणकुमारश्रेष्ठनामधेयस्य ध्रुववती समेतस्य सह कुटुम्बस्य कुत्सगोत्रोद्भवस्य तालबलि कल्याणचक्रवर्तीनामधेयस्य दीप्तिनामोच्यः नागबालनन्दिनीनामोच्यः नागबालवैष्णवीनामोच्यः सह कुटुम्बस्य विरजालगोत्रोद्भवस्य चन्द्रं श्रीनिवासनामधेयस्य भूलक्ष्मीनामोच्यः शरणनामधेयस्य धनुषनामधेयस्य सह कुटुम्बस्य नन्द्यालगोत्रोद्भवस्य विडगोटु चिन्नञ्जयनामधेयस्य कोण्डम्मानामोच्यः यजमानस्य विडगोटु नन्द्यालगोत्रोद्भवस्य विडगोटु बालाञ्जयनामधेयस्य कोण्डम्मानामोच्यः अंजन वेङ्कटशिवप्रसादनामधेयस्य अजय वेङ्कटशिवकुमारनामधेयस्य सह कुटुम्बस्य नन्द्यालगोत्रोद्भवस्य विडगोटु वेङ्कटयनामधेयस्य जयसुधानामोच्यः नवीनामधेयस्य सह कुटुम्बस्य वेलिचर्लगोत्रोद्भवस्य सानिकोम रवीन्द्रनामधेयस्य सुजातानामोच्यः वैष्णवीनामोच्यः हर्षवर्धनरेड्नामधेयस्य सह कुटुम्बस्य इंद्रगोत्रोद्भवस्य रामचन्द्ररेड्नामधेयस्य वल्लीश्वरीनामोच्यः जगन्मोहनरेड्नामधेयस्य उषश्रीनामोच्यः सह कुटुम्बस्य रेवालगोत्रोद्भवस्य मुवा वेङ्कटेश्वररेड्नामधेयस्य श्रीकुमाररेड्नामोच्यः वेङ्कटेश्वरराजशेखररेड्नामधेयस्य नारम्मनामोच्यः सह कुटुम्बस्य दगरोलगोत्रोद्भवस्य अन्नरेड्डितिरुपतिरेड्नामधेयस्य वेङ्कटतमनामोच्यः वेङ्कटसुबलनामधेयस्य जयश्रीनामोच्यः रोहितरेड्नामधेयस्य सह कुटुम्बस्य चन्नारेड्नामधेयस्य अश्विनामोच्यः चरण साईरामरेड्नामधेयस्य मणिवर्धनरेड्डिनामधेयस्य सह कुटुम्बस्य कुङ्कुडगोत्रोद्भवस्य रुद्रब्रह्मनामधेयस्य काशी महेश्वरीनामोच्यः शरण्यनामोच्यः गुरवैनामधेयस्य बालवरसम्मनामोच्यः सह कुटुम्बस्य देशलगोत्रोद्भवस्य भद्रवेङ्कटरामनामधेयस्य लक्ष्मीदेवीनामोच्यः श्रवतीनामोच्यः रेवतीनामोच्यः निहारिकानामोच्यः वेङ्कटेश्वर गौतमनामधेयस्य सह कुटुम्बस्य देशलगोत्रोद्भवस्य भद्रश्रीनिवासनामधेयस्य काशम्मनामोच्यः मनुजनामधेयस्य वेङ्कटेश्वर जसवन्तनामधेयस्य गुरम्मनामोच्यः सह कुटुम्बस्य विष्णुलगोत्रोद्भवस्य सुरभिश्रीनिवासनामधेयस्य पापयनामधेयस्य अंकम्मनामोच्यः वेङ्कटेश्वरनामधेयस्य प्रभावतीनामोच्यः हर्षितानामोच्यः भानुनामोच्यः सह कुटुम्बस्य फलालगोत्रोद्भवस्य भृगोलतिरुपतिनामधेयस्य सुबुलनामोच्यः रामेनामधेयस्य लक्ष्मीनामधेयस्य बालवेङ्कटेश्वरनामधेयस्य सह कुटुम्बस्य मिथुनकुलगोत्रोद्भवस्य मार्षरि सीतम्मनामोच्यः वेङ्कटेश्वरचरणनामधेयस्य सह कुटुम्बस्य देशलगोत्रोद्भवस्य आल्मूलचन्द्रसेनामधेयस्य आनन्दमनामोच्यः नारायणनामधेयस्य वेङ्कटरमणनामोच्यः चन्नवीरेश्वरनामधेयस्य सह कुटुम्बस्य स्वदर्शनगोत्रोद्भवस्य जवाज रविनामधेयस्य रमणीनामोच्यः भविष्यनामोच्यः कौशिकनामधेयस्य सह कुटुम्बस्य ब्रह्मालगोत्रोद्भवस्य दिव्यनामधेयस्य लक्ष्मणामोच्यः वेङ्कटेश्वरनामधेयस्य नारायणमनामोच्यः भरद्वाजनामधेयस्य हेमप्रियानामधेयस्य श्रीनिवासनामधेयस्य शारदानामोच्यः निदारनामधेयस्य सन्दीपनामधेयस्य सह कुटुम्बस्य चिन्नोलगोत्रोद्भवस्य गालिवेङ्कटनामधेयस्य कलावतीनामोच्यः नरेन्द्रकुमारनामधेयस्य अनिलकुमारनामधेयस्य यजमानस्य जरणिपिच्चमनामोच्यः सह कुटुम्बस्य कोणिसगोत्रोद्भवस्य यजमानस्य नरसेनामधेयस्य ज्योतिरामोच्यः काशीलक्ष्मीनामोच्यः शेषवनेन्द्रनामोच्यः वैष्णवीनामोच्यः भविष्यनामोच्यः श्रीनामोच्यः वेङ्कटेश्वरनामधेयस्य रवणम्मनामोच्यः सह कुटुम्बस्य पालनूरुलगोत्रोद्भवस्य मध्यजालि चिन्नमल्लिकार्जुननामधेयस्य मल्लेश्वरीनामोच्यः भरतकुमारनामधेयस्य गुरुमेघरानामोच्यः कुटुम्बस्य पमिडिकुलगोत्रोद्भवस्य अच्युत विठलवरप्रसादनामधेयस्य हेमसुप्रजानामोच्यः चक्रशिवकार्तिकनामधेयस्य मिथुनकुमारनामधेयस्य सह कुटुम्बस्य विनुकोण्डगोत्रोद्भवस्य कोण्डा राममोहनरेड्नामधेयस्य वेङ्कटेश्वरनामोच्यः विजयसागररेड्नामधेयस्य सह कुटुम्बस्य चिरुकुलगोत्रोद्भवस्य रामवेङ्कटसुब्बारेड्नामधेयस्य जोसफप्रियानामोच्यः दीक्षाश्रीनामोच्यः रमणारेड्नामधेयस्य वेङ्कटलक्ष्मीनामोच्यः वेणुगोपालरेड्नामधेयस्य सह कुटुम्बस्य काशीकुलगोत्रोद्भवस्य दोसबाररमणेनामधेयस्य वेङ्कटनन्दिनामोच्यः अखिलानामोच्यः सह कुटुम्बस्य विलेटगोत्रोद्भवस्य वेङ्कटेश्वरनामधेयस्य वेङ्कटनरसम्मनामोच्यः सुब्बारेड्नामधेयस्य मौनिकानामोच्यः लोक्यानामोच्यः कृष्णारेड्नामधेयस्य नारायणनामधेयस्य श्रीलतानामोच्यः निखिलरेड्नामधेयस्य स्नेहानामोच्यः जयन्तीनामोच्यः भव्यानामोच्यः सह कुटुम्बस्य रेवालगोत्रोद्भवस्य भुवा वेङ्कटेनामधेयस्य ईश्वरीनामोच्यः कुमारस्वामीनामधेयस्य श्रावणीनामोच्यः शनिसाईनामधेयस्य येष्कानामोच्यः सह कुटुम्बस्य पुनगशनगोत्रोद्भवस्य चक्कमधुसूदनरावनामधेयस्य चक्कस्वप्नानामोच्यः वेङ्कटचन्ननेहारिकानामोच्यः हिमवर्षनामोच्यः सह कुटुम्बस्य कामकाय विश्वामित्रगोत्रोद्भवस्य नन्दकिशोरशर्मनामधेयस्य कल्याणीनामोच्यः यजमानस्य जननीं मंगलगौरीनामोच्यः सह कुटुम्बस्य नन्द्यालगोत्रोद्भवस्य विडगोट्टु वेङ्कटस्वामीनामधेयस्य रावणम्मनामोच्यः शङ्करनामधेयस्य बालगुरुमानामोच्यः वंशीनामधेयस्य रामचरणनामधेयस्य सह कुटुम्बस्य येरुट्लगोत्रोद्भवस्य वेङ्कटवेङ्कटरेड्नामधेयस्य रावणम्मनामोच्यः वेङ्कटरामाञ्जनेयरेड्नामधेयस्य वेङ्कटप्रसन्नकुमाररेड्नामधेयस्य सह कुटुम्बस्य चिन्नोलगोत्रोद्भवस्य सिंगारेड्डी वेङ्कटेश्वररेड्नामधेयस्य पार्वतीनामोच्यः यशस्वीनामधेयस्य मोहितरेड्नामधेयस्य यजमानस्य सह कुटुम्बस्य सबान्धवस्य समुद्रकस्य सभ्रा
सभ्रातृगस्य क्षेमस्य यधेर्यवीर्यव्यभेदर्गेश्वर्यावृत्यतो धर्मार्थकाम्यमोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थं सत्संतान सौभाग्य शुभलाभार्थं आचन्द्रार्कं वंशाभिवृद्ध्यर्थं श्री गंगा पार्वती समेत रामलिंगेश्वर स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा यजमानस्य निरंतरं धर्माभिवृद्ध्यर्थं परमेश्वर प्रीत्यर्थं यजमानस्य सहकुटुम्बस्य गृहे लक्ष्मी निर्गमन द्वारा महालक्ष्मी स्थिर निवास सिद्ध्यर्थं परमेश्वर अनुग्रह प्रसादार्थं निरंतरं शिव विष्णु भक्ति परायण सिद्ध्यर्थं परमेश्वर प्रीत्यर्थं महन्यासपूर्वक रुद्रवाराभिषेकाक्षमध्य कर्म करिष्ये आदौ सिद्ध्यर्थं महन्यासं करिष्ये ओं गणानां त्वा गणपतिं हवामहे कविं कवीनां उपमश्रवस्तुं ज्येष्ठात् ब्रह्मणा आनशृण्वन्नोदिभिश्चेद साधनो गणाधिपतये नमः परमेश्वराय नमः ध्यानम् ओम शांतं पद्मासनस्थं शशिधरमकुटं पंचवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभेदं दक्षभागे वहन्तं नागम्बासिं च गण्डां प्रलयोदवहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिभं पार्वतीशं नमामि ओम गंगा प्रार्थना नमस्कार प्रजामि वो बधात पंचांगोत्राणाम् ओंकारपदं संयुक्तं ध्यायञ्च कामं मोक्षं तस्मै ओंकाराय नमो नमः नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढ नकाराय नमो नमः भूर्भुवस्वः ओं नमस्ते रुद्रमण्यवोदेश्वरे नमः नमस्ते सुधर्मणे बाहुभ्यां नमः या देशश्वतमः शिवं बभूवते नमः शिवाय शब्दा जातं प्रजानुषप्रजा वो नमः भूदेव प्रजा नमः पूर्वाङ्गत्राय नमः महादेव महात्मानं महापादनाशं महापापहं देवकाराय नमो नमः ओम भूर्भुवस्वः ओम गणपतये नमः निर्मतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः शरण्याय नमः शरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शिवाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापितं मणिमन्त्रं पवित्रम् ओम नमो भगवते रुद्राय नमः दक्षिणाङ्गरुद्राय नमः शिवं शान्तं जगन्नाथलोकानुग्रहकारणं शिवमेकं परमदेशकाराय नमो नमः भूर्भुवस्वः ओम झिं अपयितु मृत्युरमृतं नागन् वैवस्वतो अभयं कृणोतो पर्णं वनस्पति यदि वाभिनश्चिजतागुरसितानस्य हे पूर्णमो प्रजासिंहो पश्चिमाङ्गं राजमः वाहनं वृषभयस्या वासुके कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः भूर्भुवस्वः वां प्राणानां ग्रन्थिरजुरुद्रोमां जातकादिनानेनाप्यास्मानमोल्ट्राविष्णुमे विष्णुमे पाहि वो नमो पुत्राङ्गराजमः यत्र कुत्र स्थितं देवं सर्वव्यापरमेश्वरं लिङ्गं पूजये नित्यं चकाराय नमो नमः भूर्भुवस्वः ज्योरुद्रोऽग्निज्योतिषे भोषधीशुज्योरुद्रो विश्वा भुवनावेदस्मै रुद्राय नमोऽस्तु वो नमो भूर्भुवङ्गरुद्राय नमः पञ्चमुखध्यानौ तत्पुरुषाय विद्महे महादेवाय धनाकनः क्षोभनश्चर्षणीनां संक्रन्दनो निविषये कवेरशतकं सेनाजयत्सागमिन्द्रः संक्रन्दनेनानिविषेण दुष्टना युत्कारेण दुश्चवनेन दुष्टना तदिन्द्रेण जयतत्सह द्वयुधो नरिषहस्तेन पुष्टा सहिष्वहस्तैः सनसिंहभिर्वशी सद्गुस्रष्टः स युध इन्द्रो गणेन शकमशिष्ठदुत्सो बभावहजध्यो धन्वा प्रतिहिताभिरस्ता बृहस्पते प्रतिः आरथेन क्षः मित्रागं बबाधमानः प्रभञ्जन् सेनाः प्रवृणायुधाय जन्नस्माकमेध्यवितारधानां गोत्रभिदं गोपितं वज्रवाहं जयन्तमस्व प्रवृणन्तमेजसः इमकंसजातानुवीरयद्भविन्द्रकं सखायोनुसकौरबध्वं बलविघ्नाय सुवीरप्रवीरसहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहजा जैत्रमन्द्रधमादिष्टो गोपितोऽपि गोत्रान् सहसामानो दाजो वीरशतमन्युन्द्रः दुश्चवनः पृतनाषाढयुज्यो अस्माकं
याः पर्णिर्याभलापुष्पाय चक्षुषीः बृहत्प्रसूतः स्थानं जन्मगं हरः भवद्गेनान्तमजामिव वसिष्ठसत्यस्य अघोरवर्षे अष्टकृतः कर्मोटिस्मृगो योसाय च प्रभुसस्य श्रुतोदिताग्निर्गणमानष्टकाय भूं रुद्रवाराभिषेके रुद्रः सदस्याध्यायस्य श्रीरुद्रो देवता एकाध्याय श्रीछन्दः चतुर्थमः चतुर्थयः सप्तादशो ज्येष्ठो परमेश्वरे सामसदासो प्रत्येकः रुद्रवाराभिषेके रुद्रः शंकरे जगन्नाथं स्थापयामः दशपुर्णमासं मैत्री ध्यानम शंकराज चतुर्मासं मध्यमा ध्यानम इसराज सुदराज कर्तव्यस्थान शंकरागोम सुदराज होतुमात्मे गोष्ठान ध्यानम शंकर तुमनाथात्मे होतयाज महामजपुरे महान शंकराज चतुर्मासं में सिखाई विष्णुवंशराज चतुर्मासं को जय हो शिवाय ज्योतिषोमान दैत्यतया विष्णु सुदराज हरमात्मे अपराध भवस्रोविदिक बुद्धा ध्यानम ओम आगाधारण वस्त्रांत भरत ब्रह्मांड नमः ज्योतिष फाड़के कबीर सत्पुण्यवान नाम ते स्तोका प्लुतरोकमी कबीर संप्राण ध्यायति सदसिद्धये प्रभुतो प्रभुनित्यक्षमं ब्रह्मांड व्याप्तदेह भस्ते प्रजा भगवान अभिके खंडे गाला तमदा खंडसिकला शतगोदस्तः यक्षा रुद्राक्ष माला सुविदुषः शामवामुद्वेदः हरताचे रुद्रसुविदुः भयचन्द्र सूक्ष्मं